ओम मुनित्रयं नमस्कृत्य सुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अजन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र सप्तविंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् सप्तविंशे पाठे वयं तत्र सर्वादीनि सर्वनामानि इति सूत्रमादाय विचारम् आरब्धवन्तः स्मः। सर्वादीनि सर्वनामानि इत्यस्य सूत्रस्य पदपरिचयः तत्र विद्यमानस्य समस्तपदस्य विग्रहः च अस्माभिः ज्ञातः। सर्वः आदौ येषां शब्दस्वरूपाणां तानि सर्वादीनि इति तु विगतपाठे एव अस्माभिः ज्ञातमासीत्। ह्यस्तनपाठे तावत् तस्मिन् पदे तद्गुणसंविज्ञानः बहुव्रीहिः अस्ति। तस्य तद्गुणसंविज्ञानम् इति पदस्य अथवा तद्गुणसंविज्ञानः इति यत् पदं बहुव्रीहि इत्यस्य विशेषणं तस्य विग्रहः अस्माभिः ज्ञातः। ततश्च तत्र विशिष्टाः केचन विचाराः व्याख्यागताः लक्षिताः। तद्गुणसंविज्ञानस्य बहुव्रीहेः उदाहरणं यद्यपि तत्र सर्वादीनि इति भवत्येव, परन्तु द्विवाससादेव दत्तः भुङ्क्ते लम्बकर्णं भोजयेत् इत्यादीनि अपि विशिष्टानि उदाहरणानि व्याख्यात्रा प्रदर्शितानि। ततः परं तत्र अतद्गुणसंविज्ञानबहुव्रीहेः उदाहरणं चित्रगुः इति भवति इति अस्माभिः दृष्टं। ततः परं विशिष्टा काचित् तत्र चर्चा आरब्धा वर्तते यत् एषा सर्वनामसंज्ञा तदन्तस्यापि भवति अथवा तदन्तानाम् अपि भवति। नाम एते सर्वादिगणे पठिताः शब्दाः कस्यचिद् समस्तपदस्य अन्ते यदि श्रूयन्ते तर्हि तस्य समस्तपदस्यापि अथवा तदन्तस्यापि सर्वनामसंज्ञा भवत्येव। तत्र ज्ञापकम् उक्तं द्वन्द्वे च आचार्येण साक्षात् सर्वनामपदं यस्य अन्ते वर्तते तस्यापि सर्वनामसंज्ञा भवति इति नोक्तं, परन्तु स्वकीयेन व्यवहारेण स्वकीयेन शास्त्रव्यवहारेण आचार्येण तथा ज्ञापितं वर्तते। अतः तत्र कुतः कथञ्चित् द्वन्द्वे च इत्यनेन ज्ञायते इति चेत् वर्णाश्रमेतराणाम् इत्यादिषु प्रयोगेषु तत्र सर्वनामसंज्ञा निषिध्यते। कुतः तत्र द्वन्द्वः वर्तते। यदि तत्र प्राप्तायाः सर्वनामसंज्ञायाः निषेधः न क्रियेत तर्हि अत्रापि द्वन्द्वे सर्वनामकार्याणि श्रूयेरन्। कानि सर्वनामकार्याणि? सुडागमः। तर्हि वर्णाश्रमेतरेषाम् इति श्रूयेत, परन्तु प्रयोगः कः अपेक्षितः?
वर्णाश्रमेतराणां याज्ञवल्क्यस्मृतेः प्रसिद्धः प्रयोगः एषः। अतः वर्णाश्रमेतराणाम् इति प्रयोगः अपेक्षितः। वर्णाश्रमेतरेषाम् इति प्रयोगस्तु अस्माकं नापेक्षितः। अतः तत्र यदि तदन्तानां वर्णाश्रमेतरशब्दः तदन्तः वर्तते, यदि तदन्तानां तत्र सर्वनामसंज्ञैव न भविष्यत् तर्हि तस्य निषेधोऽपि व्यर्थः खलु। द्वन्द्वे च तत्र न बहुव्रीहौ इत्यतः न इति अनुवर्तते। बहुव्रीहौ अपि न भवति, तदग्रे पठिष्यते। एवं खलु, तस्य निषेधोऽपि तर्हि व्यर्थः इति चेत् द्वन्द्वे च इति निषेधः एव अत्र ज्ञापयति यत् तदन्तानामपि सर्वनामसंज्ञा भवति। आम्, क्वचित् न भवति, तत्र यत्र यत्र न भवति तत्र आचार्येण स्वयं निषेधः उक्तः वर्तते। तर्हि सार्वत्रिकः निषेधः नोक्तः, क्वाचित्क एव निषेधः उक्तः, तेन निषेधेन ज्ञायते यत् सर्वनामसंज्ञा तदन्तानामपि भवत्येव। ततः अस्माभिः दृष्टं यत् सर्वनामसंज्ञा तदन्तानां यदि भवति तर्हि प्रयोजनं किम् वा न वा, तस्याः प्रयोजनं किम् इति चेत् सर्वनामकार्याणि तेषामपि भवन्ति इति। परन्तु तत्र निदर्शनत्वेन उदाहरणद्वयम् अस्माकं पुरतः ग्रन्थकारेण उपस्थापितं। तत्र उक्तं तेन परमसर्वत्र इत्यत्र परमभवकान् इत्यत्र अकच् च सिद्ध्यति इत्यनयोः द्वयोः प्रयोगयोः क्रमशः त्रल् अपि च अकच् सिद्ध्यति। तत्र च अस्माभिः ज्ञातं गतपाठे विस्तरेण यत् तद्धितप्रत्ययः एषः त्रल्, तद्धितप्रत्यय एव एषः अकच्। एवं खलु। तद्धितप्रत्ययः सर्वदा सुबन्तादेव भवति इत्यस्ति विषयः। प्रकृते च परमसर्व इत्यत्र विद्यमानात् उत्तरपदात् सर्व इति शब्दादेव केवलात् सुबुत्पत्तिः न भवति, अपि तु परमसर्व इत्यस्मात् समग्रात् सुबुत्पत्तिः भवति। ततः सुबन्तात् तद्धितस्य त्रलः उत्पत्तिः भवति। सम्यक्। इदानीं सुबुत्पत्तौ तत्र सर्वोऽपि परमसर्व इति शब्दः ग्राह्यः, एवं किल। सुबुत्पत्तेः च परं त्रल् प्रत्ययः। त्रल् प्रत्ययः सुबन्तम् आश्रयति वा न वा। सुबन्तञ्च कदा, यदा परमसर्व इति सर्वस्मात् सुप्रत्ययः भविष्यति, न तु केवलात् सर्वशब्दात् वा न वा। यदि तदन्तेभ्यः अपि अपि च त्रलः कृते सर्वनामशब्दः अपेक्षितः इत्यपि स्मर्तव्यम्। त्रलः कृते सर्वनामशब्दः अपेक्षितः। यथा तत्र किं सर्वनाम बहुभ्यो द्वयादिभ्यः इति सप्तम्यास्त्रल् इत्यादिषु तस्य अनुवर्तनं भवति। एवं खलु। अतः तत्र त्रले सर्वनामसंज्ञकः अपेक्षितः। एवं खलु।
प्रकृते यद्यपि परमसर्व इत्यत्र अन्ते सर्व वर्तते अङ्गीकुर्मः, परन्तु तमेकं सर्व इति आदाय एव त्रल् भवितुं नार्हति। यतः सर्वनामसंज्ञाम् आश्रित्य प्रवर्तते यः त्रल् सः तत्र सुबन्तम् अपि अपेक्षते। सुबन्तं यदि यावता न भवति पदं तावता त्रल् न भवितुमर्हति। सुबन्तञ्च तत्र सर्व नास्ति, परमसर्व अस्ति। अतः तदन्तस्य सर्वनामसंज्ञा स्वीकारे एव तत्र त्रलः उत्पत्तिः सम्भवति। अहं तु केवलात् सर्व इत्यस्मात् त्रल् करोमि इति चेत् सर्व न सुबन्तं, तत्र परमसर्व इति सुबन्तं वर्तते, तदपि अपेक्षितम्। अतः तदन्तस्य सर्वनामसंज्ञा इत्युक्तम्। एवमेव अकचि अपि वर्तते। अकच यद्यपि सर्वनाम्नः अनन्तरं न भवति, तन्मध्ये भवति। प्राक्टेः अव्ययसर्वनाम्नाम् अकच् प्राक्टेः, परन्तु यावता परमभवकान् अथवा परमभवकत् भव अक् अत् भवकत् परमभवकत् इत्यस्मात् सुबुत्पत्तिः न स्यात्, तावता प्रकृते परमभवत् एवं अकचः अपि पूर्वं का स्थितिः भवति, परमभवत् इत्यस्मात् यावता सुबुत्पत्तिः न स्यात् तावता अकच् भवितुं नार्हति। भवतु नाम सः अकच् टेः पूर्वं इति, टेः परः न भवति, तथापि सुबन्तेन भाव्यन्तेन ततः एव अकच् भवति। सुबन्तञ्च तत्र केवलः शब्दस्य नाम भवच्छब्देन विहितस्य सुपः सुबन्तत्वं नास्ति। समासः इति कृत्वा परमभवत् इत्यस्य एव सुबन्तत्वं भवति। समीचीनम्। अतः सुबन्तत्वे सत्येव तद्धितोत्पत्तिः। सः च तद्धित तत्र अकच् स च सर्वनाम पदम् आश्रित्य प्रवृत्तं वर्तते। एकमेव सर्वनामपदं यदि भवत् तत्र स्वीकुर्याम तर्हि तस्य तु सुबन्तत्वं नास्ति। सुबन्तत्वं तु परमभवत् इत्यस्य अस्ति। अतः तदन्तं ग्राह्यं, तदन्तस्य सर्वनामसंज्ञा स्वीकार्या। स्वीकृते तु कृते तु तदन्तस्यापि ग्रहणे तत्र दोषो न भवति। त्रलपि निर्बाधः अकजपि निर्बाधो भवति इति एतावान् विषयः अस्माभिः गतपाठे पठितः। अत्र च विशेषेण पुनः स्मर्तव्यः कुतः इति चेत् अग्रिमः विचारः व्याख्यायां यः पठ्यते सः इदानीम् एतावत् स्मृत्वा पूर्णतया स्पष्टतां गच्छेत्। गतपाठस्य अन्ते व्याख्यायाः च पङ्क्तिः इत्थम् आसीत्। सर्वनाम्नस्मै इत्यादि सर्वनामकार्याणाम् अङ्गाधिकारस्थत्वेन पदाङ्गाधिकारे तस्य च तदन्तस्य चेति परिभाषया परमसर्वस्मै इत्यादिषु सिद्धेरित्यत आह तेनेति तदन्तस्यापि संज्ञाबलेन इत्यर्थः। सम्यक्। इदानीं वयम् अग्रिमस्य पाठस्य आरम्भं कुर्मः। अग्रिमः च पाठः अधुना अजन्तपुल्लिङ्गप्रकरणस्यास्य 28 पाठः भवति आरब्धः। एवं खलु? कथयति अग्रे। सिद्ध्यति इति मूले उक्तं खलु, परमभवकान् इत्यत्र अकच् च सिद्ध्यति, नाम अकच् अपि सिद्ध्यति, तत्र त्रलपि सिद्ध्यति इति। अग्रे कथयति। सप्तम्यास्त्रल् इति सप्तम्यन्तात् सर्वनाम्नः विधीयमानः त्रल्
पश्यन्तु, सप्तम्यन्तात्रल् इत्युक्तं, सप्तमी च का? सुबेव खलु? ङी ओस् सुप्, ते सुपः एव खलु, सुप्रत्याहारे एव खलु अन्तर्भवन्ति, अतः सुबन्तादेव त्रल् भवति, एवं खलु? सर्वनाम्नः विधीयमानः त्रल् अव्ययसर्वनाम्नाम् अकच् प्राक्टेः, एवं खलु? इति अज्ञाताद्यर्थेषु विधीयमानः अकच् च सिद्ध्यति इत्यर्थः। अज्ञातादिषु अर्थेषु अग्रे पठिष्यते अस्माभिः, तेन अकच् इत्यपि सिद्ध्यति। सम्यक्। मन्ये एतयोः पङ्क्त्योः इतोपि विस्तारेण वक्तव्यस्य अपेक्षा नास्ति अस्माभिः, तत्र क्रमशः श्रुतम् एव। अग्रे चकारात् पञ्चम्यास्तसिल् इति तसिल् च। तसिलः विषये अपि एवमेव वर्तते। तत् पञ्चम्यन्तात् तसिल् भवति, अग्रे पठिष्यते। पञ्चम्यास्तसिल् कुतः, यतः, ततः इत्यादयः प्रयोगाः अग्रे पठिष्यन्ते। तत्रापि एषैव रीतिः, अथवा परमसर्वतः इत्यपि प्रयोगः अर्हत्येव भवितुम्। समीचीनम्। एतावान् विषयः मूले या पङ्क्तिः उक्ता वर्तते तस्य अवगमनाय पर्याप्तः। इतः अग्रे व्याख्याता प्रौढग्रन्थस्य लघुशब्देन्दुशेखरस्य अथवा शब्देन्दुशेखरस्य, तत्र शब्देन्दुशेखरः, लघुशब्देन्दुशेखरः, बृहच्छब्देन्दुशेखरः, एवं रीत्या शेखरौ स्तः। उभयत्रापि विषयेषु प्रायशः साम्यं भवति, अत्र किञ्चित् लाघवं भवति लघुशब्देन्दुशेखरे। भवतु नाम सः ग्रन्थः कः इति चेत् वयं जानीमः एव, अस्माभिः पूर्वमपि तस्य परिचयः तदा तदा उक्त एव। सिद्धान्तकौमुद्याः व्याख्याग्रन्थः प्रौढमनोरमा, एवं खलु? तादृशः एव प्रौढः ग्रन्थः शब्देन्दुशेखरः इति भवति। तच्च द्विधा, लघुशब्देन्दुशेखरः, बृहच्छब्देन्दुशेखरः। अस्तु, तत्रत्यान् विचारान् एव आदाय इदानीं व्याख्याता किञ्चिदग्रे वदन्नस्ति कञ्चन विशेषम्। यद्यपि विषयः एषः प्रौढः, कदाचित् एतत् सम्बद्धाः अन्ये विषयाः अस्माभिः नापि श्रुताः स्युः, अग्रिमप्रकरणेषु पठिष्यन्ते, तथापि भवन्तः यावत् शक्यम् अवधानेन एतत् शृण्वन्तु। समीचीनं। तर्हि किं कथयति पश्यन्तु। न च अवयवगतसर्वनामत्वेन तत्सिद्धिरिति वाच्यम् इति। नाम परमसर्व, परमभवत्, परमसर्व इत्यस्य अवयवः वर्तते एकः सर्वशब्दः। परमसर्व इति समस्तशब्दस्य अवयवः सर्वशब्दः। परमभवत् इत्यत्र परमभवत् इत्यस्य अवयवः वर्तते भवति इति शब्दः, एवं खलु? तर्हि तत्र तस्य अवयवमात्रस्य वयं सर्वनामसंज्ञां वदामः, अपि च तस्य सिद्धिः जायेत। नाम त्रलः सिद्धिः, अकचः सिद्धिः, तसिलश्च सिद्धिः जायेत। तथा न वक्तव्यम् इति कथयति। कुत्सिते इति सूत्रभाष्यरीत्या, यद्यपि तथा किमर्थं न वक्तमिति सरलतया पूर्वं समाधानम् उक्तमेव वर्तते, अत्रापि तादृशमेव उच्यमानं वर्तते, परन्तु प्रौढैः शब्दैः उच्यमानं वर्तते। पश्यन्तु किं कथयति। कुत्सिते इति सूत्रभाष्यरीत्या एकं सूत्रमस्ति कुत्सिते, तत्र भाष्यकारेण प्रतिपादितम् अस्ति। किं
नाम भाष्यरीत्या, नाम तत्र भाष्ये यथा विषयः प्रस्तुतः तद्रीत्या, रीतिः नाम तत्प्रकारेण संख्याकारकाभ्यां पूर्णार्थस्य इतरान्वयेन, संख्या या भवति, कारकञ्च यद्भवति, ताभ्यां यः पूर्णार्थः भवति, कस्यचित् पदस्य यः पदः लभ्यते, यः पदार्थः अस्माकं सविधे पूर्णतया अवगतः भवति, पदस्य अर्थः यः पूर्णतया अवगतः भवति, तादृशस्य पूर्णार्थस्य तत्र कथयति अग्रे इतरान्वयेन सुबन्तादेव तद्धितोत्पत्त्यवगमेन। एवं खलु? नाम संख्याकारकाभ्यां पूर्णार्थः, नाम पूर्णार्थः कश्चन यः ज्ञातः भवति, एवं खलु? नाम इतरान्वयेन, नाम इतरः नाम अपरः, अपरेण सह सम्बन्धेन, यस्य तत्र नाम कश्चन तत्र तद्धितेषु किं भवति नाम प्रायशः यानि पदानि भवन्ति तानि पदानि विशेषणपदानि भवन्ति, तेषां सम्बन्धः अन्यस्मिन् कस्मिंश्चित् भवति, एवं खलु? नाम विशेष्यः यः भवति, तत्रापि बहुव्रीहिवत् अन्यपदार्थः कश्चन भवति, भिन्नः एव भवति, एवं खलु? अतः तत्र तदेव नाम भाष्ये एषः सिद्धान्तः प्रतिपादितः वर्तते, सुबन्तादेव तद्धितोत्पत्तिः भवति इति अभिप्रायः अत्र वचनस्य। पुनः पश्यन्तु, सूत्रभाष्यरीत्या संख्याकारकाभ्यां पूर्णार्थस्य इतरान्वयेन, नाम संख्याद्वारा कारकद्वारा च पूर्णः अर्थः यः अवगतः भवति, तद्धितौ कारकमपि भवति, संख्या अपि भवति, प्रातिपदिकं भवति। अतः प्रातिपदिकं यदि अस्ति तर्हि तत्र लिङ्गसंख्या, जातिः, व्यक्तिः, लिङ्गं, संख्या, कारकम्, एते पञ्चप्रातिपदिकार्थाः तत्र भवन्त्येव, एवं खलु? परन्तु संख्याकारकयोः विशेषेण तत्र पूर्णार्थस्य अवगमनाय योगदानं भवति। अतः एतादृशसम्बन्धेन अन्वयेन इतरान्वयेन सुबन्तादेव तद्धितोत्पत्त्यवगमेन, नाम सुबन्तादेव तद्धितोत्पत्तिः भवति इति भाष्यकारेण तत्र प्रतिपादितं वर्तते। अस्मिन् विषये यद्यपि विस्तरेण सूक्ष्मतया क्रमशः द्रष्टव्यं चेत् तर्हि भाष्यम् उद्घाट्य द्रष्टव्यं कुत्सिते इति। तथापि अत्र सामान्येन अस्माभिः किं वक्तुम् इच्छति ग्रन्थकारः इति ग्राह्यं। नाम सुबन्तादेव तद्धितोत्पत्तिः भवति, किमर्थं भवति, तत्र कारणमुक्तं वर्तते। एतानि कारणानि यद्यपि वयं तद्धितप्रकरणे अपि पठिष्यामः अग्रे, यत् सुबन्तादेव तद्धितोत्पत्तिः कुतः इति यद्यपि अग्रे वयं पठिष्यामः। कथयति, सुबन्तादेव तद्धितोत्पत्त्यवगमेन सर्वनामप्रकृतिकसुबन्तार्थगत कुत्सादिविवक्षायाम्, एवं खलु? नाम सर्वनामप्रकृतिकं यत् सुबन्तं वर्तते, यस्य सुबन्तस्य प्रकृतिः सर्वनामशब्दः कश्चन वर्तते, तदर्थगत सुबन्तार्थगत कुत्सादिविवक्षायां, नाम कुत्सादिकं, कुत्सा अथवा अज्ञातता अथवा यस्मिन् अर्थे सः सर्वनामशब्दः तत्र यः अर्थः तस्मात् सर्वनामशब्दात् विवक्षितः भवति, स च यथा त्रलः सप्तम्यः अर्थः गम्यते, अकचा अज्ञातार्थः वा कुत्सार्थः वा अवगतः भवति, तसेः तसिलः सकाशात् पञ्चम्याः अर्थः अवगतः भवति, एवं खलु? कथयति विवक्षायां सर्वनामावयवटेः, नाम सर्वनामशब्दस्य अवयवः यः वर्तते टिः, एवं खलु? नाम यथा सर्व इत्यत्र भवति इत्यत्र अत् इति, टेः प्राक् अकच् इत्यर्थपर्यवसानात्, टेः प्राक् एव अकच् भवति, ततः अपि पूर्वं तस्य सुबन्तत्वम् अपेक्षितं, ततः प्रागेव तत्र अकच् भवति, तदनन्तरमेव तत्र अकच् भवति, टेः प्राक् इति पर्यवसानात्, नाम एतादृशसिद्धान्तावगमात्
तदन्तसंज्ञा भावे। नाम तदन्तसंज्ञा यदि तस्य सर्वनामशब्दस्य नोच्येत तदसिद्धेः इति भावः। नाम तस्य असिद्धिरेव तर्हि स्यात्। कस्य? सर्वनामसंज्ञाम् आश्रित्य क्रियमाणस्य अथवा कृतस्य अकजादिकार्यस्य। किमपि नास्ति, विशिष्टैः शब्दैः अत्र उक्तमस्ति, यथा अस्माभिः पूर्वं प्रतिपादितं। नाम प्रकृते यदि तदन्तस्य सर्वनामसंज्ञा न श्रूये नोच्येत तर्हि परमभव इत्यादिषु केवलस्य अन्ते विद्यमानस्य तस्य समस्तपदस्य अवयवभूतस्य सर्वभवति इत्यादि सर्वनामसंज्ञकस्य केवलस्य सर्वनामसंज्ञा स्वीकारे त्रल् अकजादयः न स्युः। यतः तेभ्यः सुबन्तत्वम् अपेक्षितं, सुबन्तत्वं च तदन्तस्य एव तत्र अस्ति। यतः समस्तपदात् तत्र सुबुत्पत्तिः भवति। यावता च सुबुत्पत्तिः न तावता सर्वनाम कार्यं न भविष्यति। त्रल् अकच तसिल् एवं खलु। सुबुत्पत्तिः च तदन्तात् वर्तते, न तु तदवयवमात्रात्। अतः एतादृशव्यवस्थायाः प्रतिपादनाय तत्र एषा संज्ञा तदन्तानां सर्वनामशब्दानाम् अपि भवति इति सिद्धान्तः अतीव विचिन्त्य भाष्यादिग्रन्थान् दृष्ट्वा प्रतिपाद्यते अभियुक्तैः विद्वद्भिः इत्यर्थः। समीचीनम् इति कश्चन उद्ग्रन्थस्थः विषयः अपि अत्र उपस्थापितः। विशेषाय तु भाष्यादिकं शेखरादिकं च तदीयाश्च व्याख्याः अपि द्रष्टव्याः, तासु अपि अवतरणीयं। ततः इतोपि अधिकता स्पष्टता भवति। यदि वयं प्रथमप्रवेष्टारः व्याकरणे तर्हि तु सद्यः श्रोतव्यं तावदेव। अग्रे एतत् सम्बद्धाः विषयाः यदा ज्ञाताः भविष्यन्ति तदा इतोपि स्पष्टता भविष्यति। समीचीनम्। एवं तर्हि एषः कश्चन सिद्धान्तः। अस्य सिद्धान्तस्य अग्रे प्रयोजनानि भविष्यन्ति। तदन्तस्यापि इयं संज्ञा तत्तत् प्रकरणे अस्य सिद्धान्तस्य आवश्यकता भविष्यति। अतः तत्र आवश्यकतानुसारम् एषः सिद्धान्तः पुनः अस्माकं पुरतः स्मृतः भविष्यति। अस्मिन् सिद्धान्ते च वयं दार्ढ्यं प्राप्स्यामः। इदानीम् एतावता तु सर्वनामगणे पठितानां शब्दानां सर्वनामसंज्ञा सिद्धा। तत्र प्रथम एव शब्दः कः? सर्व इति। ततः तत्र प्रथमाविभक्तेः एकवचने यथा रामः इति रूपं साधितं तद्वत् अत्रापि सर्वः इति रूपं सिद्ध्यति। नास्ति तत्र भेदः। सुप्रत्ययः सस्य ऋत्वविसर्गे सति सर्वः इति सिद्ध्यति। ततः द्विवचने औ इति प्रत्ययः भवति। यथा रामौ इति रूपं साधितं तद्वत् सर्वौ इत्यपि सिद्ध्यति। सर्व औ तत्र पूर्वसवर्णदीर्घः प्राप्तः भवति, परन्तु तस्य नादीचि इत्यनेन निषेधः क्रियते। ततः वृद्धिरेचि इत्यनेन वृद्धिः लब्धावकाशः भवति अत्रापि। अतः सर्व औ सर्वौ इति रूपं सिद्धं भवति। सम्यक्। प्रथमपुरुषस्य एकवचने, क्षन्तव्यः, प्रथमायाः विभक्तेः एकवचने द्विवचने च
अकारान्तसर्वनामशब्देषु पुल्लिङ्गे नास्ति कश्चन विशेषः। बहुवचने अस्ति विशेषः प्रथमायां विभक्तौ। किं रूपं भवति इत्येतत् सर्वे, एवं खलु। राम इति शब्दवत् रामाः इति यथा प्रथमयोः पूर्वसवर्णः इत्यनेन साधितः पूर्वसवर्णदीर्घं कृत्वा, तद्वत् प्रकृते सर्वाः इति रूपं पुल्लिङ्गे न भवति। कुतः? तद् ज्ञातव्यं वर्तते। कुतः नाम प्रथमम् उत्तरं तु कुतः इति चेत् संस्कृतभाषायां तथा व्यवहारः सर्वशब्दविषये पुल्लिङ्गे न क्रियते। विषयः समाप्तः भवति अत्रैव। परन्तु शब्दानुशासनगतः नियमः कः तत्र? कथं व्युत्पाद्यते? कथं तस्य व्युत्पादनं क्रियते इति अधुना पठनीयं वर्तते। सम्यक्। अपि च एतादृशस्थलेषु किं भोः, अस्माभिः तु लौकिकीं संस्कृतभाषां श्रुत्वा लौकिकाः शब्दाः ज्ञायन्ते। एते एवम् एवं व्यवहर्तव्याः, रामाः इति बहुवचने, सर्वे इति बहुवचने। तत्र बहुवचने रामे इति न व्यवहर्तव्यम्, अत्र बहुवचने सर्वाः इति न व्यवहर्तव्यम् इति लौकिकशब्दानेव दृष्ट्वा ज्ञायते, श्रुत्वा वा पठित्वा वा। वैदिकाः सन्ति ये शब्दाः, तान् वेदमन्त्रान् पठित्वा अथवा वैदिकशब्दान् पठित्वा ज्ञास्यामः। का आवश्यकता व्याकरणस्य इति चेत्, तदर्थं जीवने अवश्यं भगवता महाभाष्यकारेण पतञ्जलिना रचितस्य महाभाष्यस्य अवरतः अर्थात् न्यूनातिन्यूनं तत्र प्रथमं पस्पशाह्निकम् अवश्यं पठनीयम्। सः तत्र कथयति किमर्थं व्याकरणम् अध्येतव्यं। ततः नेत्रोन्मीलनं भवति यत् सत्यं व्याकरणम् एकं शास्त्रं, येन शास्त्रेण अन्येषां शास्त्राणां परिचयः प्राप्तः भवति। शास्त्रान्तरेषु च प्रवेशः शक्यः भवति, नान्यथा भवतु। तर्हि कथयति सर्वशब्दात्, व्याख्यातारम् अनुसरामः, सर्वशब्दात् जसि, यतः प्रथमाविभक्तिः वर्तते, बहुवचनं च वर्तते, कथयति पूर्वसवर्णदीर्घे प्राप्ते। जसि परतः पूर्वसवर्णदीर्घः प्राप्तः, परन्तु सः नापेक्षितः। कथयति नाम तत्र सूत्रम् आरभ्यते किं, जसः शी इति सूत्रे द्वे पदे स्तः। जसः इति एकं पदं, शी इति पदान्तरं। सम्यक्। तत्र जसः इत्यत्र पञ्चमी विभक्तिः भवति, नैव क्षन्तव्य, षष्ठी विभक्तिः भवति। यदि पञ्चम्यामपि जसः इत्येव भवति जसशब्दस्य इति वयं जानीमः, परन्तु प्रकृते पञ्चम्याः प्रसङ्गः नास्ति। कथं ज्ञायते? व्याख्यानेन ज्ञायते। तद्व्याख्यानमेव खलु वयम् अधुना कुर्वन्तः शृण्वन्तश्च स्मः। अस्तु, जसः इत्यत्र का पञ्चमी विभक्तिः। शी इति अपरं पदं सूत्रे अस्मिन् भवति। शी इति यत् पदम् अस्ति, तस्य पदस्य अन्ते ई इति दृश्यते। तर्हि जिज्ञासा जायते, किम् इदं पदं स्त्रीलिङ्गे वा पुल्लिङ्गे वा नपुंसकलिङ्गे वा इति चेत्, इदं पदम् अविभक्तिकं पदं वर्तते। नाम अत्र प्रथमा विभक्तिः अत्र भवति, परन्तु तस्याः लुक् जातः भवति।
लुप्तप्रथमाकम् इदं पदम् इति वक्तव्यं। लुप्ता प्रथमा यस्य पदस्य तत् लुप्तप्रथमाकं पदं स्वार्थे तत्र समासान्तः प्रत्ययः भवति, बहुव्रीहौ ज्ञास्यते। लुप्तप्रथमा इत्यस्मात् क इति। व्यूढः उरस् उरः व्यूढम् उरः यस्य सः व्यूढो रस्क इतिवत्। अस्तु, तर्हि लुप्तप्रथमाकम् इदं पदं भवति। लुप्तप्रथमाकं पदमिदं लिङ्गविशेषं न भजन्ते। यस्य लिङ्गविशेषस्य परिज्ञानम् अथवा विधानं न भवति तद् नपुंसकलिङ्गकोटौ एव स्थाप्यते, न च अत्र अस्य लिङ्गनिर्णयेन किमपि प्रयोजनमपि अस्ति। अयं कश्चन आदेशः वर्तते वस्तुतः, ज्ञास्यते अग्रे। कथयति व्याख्याता, अतो भिस इत्यस्मात् अत इत्यनुवर्तते इति। अतो भिस ऐस् इत्यस्मात् अतः इत्यस्य अनुवर्तनं भवति, तत् पञ्चम्यन्तम् अस्ति। सम्यक्। सूत्रं पूर्वम् अस्माभिः पठितमेव। ततः परं कथयति, सर्वनाम्नस्मै इत्यतः सर्वनाम्न इत्यनुवर्तते। सप्तमाध्यायस्य खलु प्रसङ्गः एषः। अतः तत्रत्यानि सूत्राणि द्रष्टव्यानि प्राक्तनानि, तेभ्यः इदमिदमनुवर्तते। यतः तत्रैव प्रथमपादस्य 17 इदं सूत्रं जसश्री यदस्माभिः पठ्यमानं वर्तते। सम्यक्। अतोभिः स ऐस् इत्यस्मात् अतः इत्यनुवर्तते इत्युक्तं। ततः सर्वनाम्नस्मै इत्यतः सर्वनाम्नः, एवं सर्वनाम्नः इत्यत्र चिन्तनं कुर्मः। नाम अस्य पदस्य अनुवृत्तिचिन्तने वयं स्मः। सर्वनाम्नः इति यत् पदम् अनुवर्तते खलु, तदपि पञ्चम्यन्तमेव सर्वनामन् इति शब्दस्य। एवं खलु। तदाह नाम सूत्रार्थं कथयति, अदन्तादित्यादिना मूले पश्यन्तु। अदन्तात् सर्वनाम्नः परस्य जसः शी स्यात्। नाम सर्वनामशब्दः तादृशः कश्चन यस्य अन्ते अकारः भवति, अदन्तः सः स्यात्। अतएव तत्र उक्तम् अदन्तात् इति। एवं खलु। अतः तादृशात् अकारान्तात् पारातः यः जस् इति प्रत्ययः, तस्य स्थाने शी इति आदेशो भवति। एवं किल। तर्हि प्रकृते अपि सर्वशब्दः अदन्तः वर्तते, ततः परतः जस् वर्तते, तस्य स्थाने शी इति आदेशः भवति। व्याख्यायां प्रवेक्ष्यामः अग्रे। ततः आदौ सर्वेति रूपसिद्धिं कृत्वा आगच्छामः, सरलतया सामान्यतया च। यतः ततः परम् अत्रापि विशिष्टेषु सिद्धान्तेषु प्रवेष्टव्यं वर्तते, अतीव सूक्ष्मदृष्ट्या च, अवधानेन च। अस्तु। तर्हि किं, सर्वशब्दात् जस् प्रत्ययः, तस्य जसः स्थाने शी इति आगच्छति। शी इत्यत्र यः शकारः, तस्य इत् संज्ञा भवति, ई इत्येव अवशिष्यते। सर्व ई। सर्वस्य स्थाने नाम समग्रस्य जस् इत्यस्य स्थाने एष शी इति आदेशः भवति। केन, कया परिभाषया? अनेकाल्शित् सर्वस्य इत्यनया। अनेकाल्त्वात् भवति वा शित्वात् भवति वा, तत्रैव अत्र विशिष्य विचारः अग्रे करिष्यते। भवतु। तर्हि का स्थितिः? शी इत्यस्य किमवशिष्टम्? ई। का स्थितिः जाता? सर्व ई मेलनेन, नाम तत्र आद्गुणः इत्यनेन गुणकरणेन गुणे सति सर्वे इति रूपं सिद्धं भवति। सम्यक्। इदानीम् आगच्छन्तु, किं कथयति व्याख्याता। शी इति दीर्घोच्चारणं नपुंसकाच्च इत्युत्तरार्थं वदामि।
शि इति वदति चेदपि सर्वे इति रूपं सिद्ध्यति खलु इति पूर्वपक्षः अस्ति अत्र। जसः शि तस्य कः ह्रस्वः इकारः खलु अवशिष्यते, तस्य ह्रस्वस्य इकारस्य अपि च ततः पूर्वं विद्यमानः यः अकारः अनयोः द्वयोः गुणः भवति, सर्वे इति रूपं लभ्यते खलु। कुतः दीर्घः ईकारः पठनीयः, गौरवं भवति खलु चेत् तथा न भोः। जसः शी इत्यत्र पठितः शी जसः शी इति सूत्रस्य कृते एव अपेक्षितः इति नास्ति भोः। सः इतः अग्रे विद्यमानं सूत्रं प्रति अपि गमिष्यति। एष शी अथवा इदं शी इति पदं लुप्तप्रथमाकं, तत्र दीर्घ एव ईकारः अपेक्षितः। किं तत्सूत्रं वर्तते नपुंसकाच्च इत्युत्तरार्थं, नाम इतः अग्रे यत् सूत्रं वर्तते जसषि इति इत्यत्र तत्र अष्टाध्याय्यां तत्सूत्रं प्रति अपि अस्य षि इत्यस्य अनुवर्तनम् अपेक्षितम्। अतः अत्र दीर्घः इ इति पठितः एकेन शरेण सन्धानद्वयं साध्यते। तथैव न सूत्रकारस्तु अतीव लाघवेन महान्ति कार्याणि करोति, यथा पूर्वत्र सिद्धं समाप्तं कियती महती व्यवस्था तेन कृता पश्यन्तु। अस्तु अग्रे तर्हि नाम नपुंसकाच्च इत्यत्र किमर्थं दीर्घः इ अपेक्षितः तदपि अत्र किञ्चित् वदन् अस्ति, विशेषेण तु तत्र अजन्तनपुंसकलिङ्गप्रकरणे स्फुटीभविष्यति। कथयति तेन वारिणी इति सिद्ध्यति। वारिणी इत्यत्र अन्ते भवन्तः दीर्घम् ईकारं पश्यन्तः सन्ति खलु, सः अस्मात् शी इत्यस्य सकाशात् लभ्यते। एवं खलु, तत्रापि जस् भवति तस्य स्थाने शी भवति, तस्य ई दीर्घः अवशिष्यते, अतः वारिणी इति भवति। अतः नास्ति गौरवं, सर्वं विचिन्त्य एव सूत्रकारेण उक्तं वर्तते। अग्रे कथयति अनेकाल्त्वादिति, मूले पश्यन्तु, अनेकाल्त्वात् सर्वादेशः इति कथयति। भोः प्रकृते अनेकाल्त्वात् सर्वादेशः अस्ति, नाम केन अनेकाल्षित् सर्वस्य इति। तर्हि भवतां जिज्ञासा जायेत, कथम् अनेकः अल् कथं वर्तते शी इत्यत्र? अनुबन्धानां तु परिगणनं न भवति। अनुबन्धः कः अस्ति अत्र? शकारः, तस्य तु लशक्वतद्धिते इत्यनेन इतसंज्ञा भवति, इ इत्येव अवशिष्यते। अनुबन्धानां ग्रहणं न भवति इति तु वयं पूर्वमेव पठितवन्तः अनुनासिकः इत्यादि निर्देशात्। अतएव अणप्रत्याहारे ऋलुक् इति सूत्रे विद्यमानः ककारः न गृह्यते, अन्यथा अनुनासिक इत्यत्र आदौ अपि यणादिकं भवति, अनिष्टं भवति, अनुनास्कः इति भवति। तर्हि कथं वा अत्र शी इत्यत्र अनेकः अल् इति उच्यते? यदि शी इत्यत्र अनेकः अल् तर्हि तस्य आदेशेऽपि श्रवणं खलु स्यात्। इतः एव अवधानेन श्रोतव्यं, यतः पूर्वपक्षः सम्यक् श्रुतः ततः अग्रे स्पष्टता पूर्णतया भविष्यति। सम्यक्। तर्हि शी इत्यत्र शकारस्यापि इत्संज्ञकस्य ग्रहणं स्यात्। कुतः ग्रहणचर्चा? यतः व्याख्यातरा ग्रन्थकारेण किम् उच्यमानमस्ति? अनेकाल्त्वात् सर्वादेशः। तत्र अल् द्वयमस्ति, श अपि च इ, अतः अनेकाल्त्वात् सर्वादेशो भवति। परन्तु तथा कथं भोः? भवता एव उक्तम्, अत्र शकारस्य इतसंज्ञा भवति, इ अवशिष्यते, ततः गुणः क्रियते। कथम्? अनुबन्धस्य तु ग्रहणं न भवति। ग्रहणं न यदि भवति तर्हि
शी इति शी इत्यत्र विद्यमानस्य शकारस्य निष्पन्ने रूपे अपि श्रवणं स्यात्। तर्हि सर्वे इति रूपं न स्यात्, सर्वशी इति रूपं स्यात् प्रथमाविभक्तेः बहुवचने। परन्तु तथा रूपं भवति वा? न, तत्तु अनिष्टं रूपं, वा न वा? तर्हि प्रकृते कथमुच्यते अनेकाल्त्वात् सर्वादेशः? तदधुनः अवगम्स्यते अस्माभिः, तत् श्रोतव्यं वर्तते। पश्यन्तु व्याख्याता कथयति। ततश्च शी इत्यत्र पूर्वं अनेकाल्त्वादिति, ततः परं पश्यन्तु, न तु षित्वप्रयुक्तं सर्वादेशत्वम् अत्रेति बहवः। प्रकृते षित्वप्रयुक्तं सर्वादेशत्वं नास्ति। नाम अनेकाल् सर्वाद् अनेकाल् किं कथम् अनेकाल् षित् सर्वादेशः इति खलु सूत्रम्। यः आदेशः अनेकाल् भवति सः सर्वस्य स्थाने भवति, अथवा यः आदेशः षित् भवति सः अपि सर्वस्य स्थाने भवति इति खलु उक्तम्। परन्तु यद्यपि सत्यम्, अयम् आदेशः यः वर्तते शी प्रकृते जसः स्थाने यः विहितः सः षिदेव, वा न वा? परन्तु अस्य स्थाने, नाम अस्य जसः स्थाने शी इति आदेशः षित्वात् न भवति, अनेकाल्त्वादेव भवति इति सिद्धान्तः। ज्ञातव्यम् अस्ति अस्माभिः यत् कथं तत् इति, तत्रैव युक्तिः अस्ति। पश्यन्तु अग्रे कथयति, न तु षित्वप्रयुक्तं सर्वादेशत्वम् अत्र इति भावः। नाम षित्वप्रयुक्तं सर्वादेशत्वम् अत्र नास्ति, परन्तु अनेकाल्त्वप्रयुक्तं सर्वादेशत्वम् अत्र वर्तते। अर्थात् शिदमाश्रित्य अथवा शकारानुबन्धमाश्रित्य अनेकाल् सर्वस्य इत्यनेन प्रकृते सर्वादेशः न विधीयते समग्रस्य जसः स्थाने, अपि तु अनेकाल्त्वम् आश्रित्य श इ अल्द्वयम् आश्रित्य प्रकृते सर्वादेशः अस्ति इति सिद्धान्तः वर्तते। तर्हि आरब्धाया समस्या तस्याः किं समाधानम्? एवं खलु, तस्याः समाधानम् अत्र अहम् इदानीं सरलतया आदौ कथयामि, ततः परम् अत्र व्याख्यायां प्रवेष्टव्यं। समीचीनम्। अतः इतः परं किञ्चित् मां शृण्वन्तु। विषयस्य सरलतायै आदौ एव कथयामि। विषयः यद्यपि सर्वोऽपि सरलः, परन्तु एकवारम् अवगतः खलु भवेत्, ततः परं सः सरलः भवति। अतः पश्यन्तु, अत्र शृण्वन्तु। शी इत्यस्य शकारस्य इतसंज्ञा खलु उच्यते। सत्यं, केन उच्यते इत्येतत् भवद्भिः रामान् इति प्रयोगः यदा साधितः, तत्र कः प्रत्ययः विहितः रामशब्दात्? भवन्तः वदन्ति शस् इति प्रत्ययः विहितः। समीचीनं। तत्र शस् इत्यत्र यः शकारः, तस्य शकारस्य इतसंज्ञा भवद्भिः केन विहिता? तर्हि भवन्तः झटिति वदन्ति लशक्वतद्धिते। तस्य अर्थः कः? किञ्चित् सूक्ष्मतया अत्र अवधानं कुर्वन्तु, स्मरन्तु च। न स्मरणे अस्ति तर्हि गत्वा पश्यन्तु किं कथयति तत्। तद्धितवर्जप्रत्ययाद्याः, नाम तद्धितभिन्नाः सन्ति ये प्रत्ययाः, तेषाम् आद्याः, नाम आदौ ये वर्तन्ते, आरम्भस्थाः ये वर्तन्ते, के? लशकवर्गाः। लकारः, शकारः, कवर्गस्थः विद्यमानश्च कश्चन वर्णः।
अथवा कवर्गवर्णाः इतः स्युः इत संज्ञकाः भवन्ति इति खलु तस्य अर्थः। तर्हि तत्र तस्मिन् सूत्रार्थे यत्र अवधानं कर्तव्यं लषक्वतद्धिते इत्यत्र यस्मिन् अंशे अवधानं कर्तव्यं सः अंशः अस्ति प्रत्ययाद्याः। प्रत्ययस्य आदिमाः ये वर्तन्ते लकार शकार कवर्गाः तेषामेव इति संज्ञा। सम्यक्। यस्तु प्रत्ययः न तस्य तु इत संज्ञा न भवति। यः प्रत्ययः नास्ति किंचन शब्दस्वरूपं तस्य प्रत्ययस्य आरम्भे यदि लकारः शकारः कवर्गः वा यदि अस्ति तर्हि तस्य इत संज्ञा भवितुं नार्हति। अत्रैव समाधानमस्ति। अवगच्छन्तु, पुनः शृण्वन्तु। नाम कश्चन प्रत्ययः भवेत् केनचन शब्दस्वरूपेण प्रत्ययत्वेन भाव्यमादौ प्रत्ययकोटौ सः परिगणितः स्यात्। अष्टाध्याय्यां स्वौजस्मौढ्षष्टाभ्यां विस् इति वा तिप्तस्थि इति वा तद्धितप्रत्ययः वा कृतप्रत्ययः ये केऽपि वा, परन्तु तद्धितप्रत्ययाः अत्र तु न परिगण्यन्ते। तेषां निषेधः अतद्धिते लषक्वतद्धिते अतद्धिते एव अयं विषयः। एवं खलु। तर्हि प्रकृते तत्र पश्यन्तु भवन्तः, शीयः वर्तते खलु, सः प्रत्ययः नास्ति, परन्तु कदा यावत्? तदा यावत् पर्यन्तं सः जसः स्थाने आदेशत्वेन नागच्छेत्। शी इत्यस्य प्रत्ययत्वं तदैव यदा सः जसः स्थाने आगतः भवति। जसः स्थाने आगत्य जसः स्थाने शी इति आदेशः यदा भवति तदादेशात् परं तस्य प्रत्ययत्वं भवति इति कथम् इति चेत् जस् कश्चन एकः प्रत्ययः वर्तते। प्रत्ययस्य स्थाने विधीयते शी इति आदेशः। ततः स्थानिवद्धर्मम् आश्रित्य प्रत्ययधर्मः अस्मिन् प्रविष्टः भवति। तदनन्तरम् अत्र विद्यमानस्य शकारस्य इत संज्ञा भवति। सम्यक्। इदानीं जसः स्थाने शी इति आदेशः शित्वात् वक्तुं न शक्यते। कुतः? यतोहि आदेशात् पूर्वम् एष शी यः वर्तते तस्मिन् विद्यमानस्य शकारस्य इत संज्ञा एव नास्ति। वा न वा? आदेशावस्थायाः प्राप्तेः प्राक् एषः शी शित् नास्ति। कुतः? सः आदेशत्वेन न प्रवृत्तः वर्तते, अतः तस्मिन् प्रत्ययधर्मः न प्रविष्टः वर्तते। स्थानिवद्भावेन प्रत्ययधर्मः यदि न प्रविष्टः वर्तते तर्हि लषक्वतद्धिते इत्यनेन सूत्रेण तस्य इत संज्ञा अपि कर्तुं न शक्यते। यदि च तस्य इत संज्ञा नास्ति तर्हि सः शित् अपि नास्ति। शित् यदि नास्ति तर्हि अनेकाल् शित् सर्वस्य इत्यनेन सूत्रेण शित्वम् आश्रित्य
इत्य सर्वादेशः कर्तुं न शक्यते। अतः प्रकृते अनेकाल्त्वादेव सर्वादेशः वक्तव्यः। यावत् पर्यन्तं तस्मिन् विद्यमानस्य शकारस्य इत संज्ञा न भवति तावत् पर्यन्तं सः अनेकाल एव। तत्र शकारोऽपि अस्ति ईकारोऽपि अस्ति, उभौ अपि स्तः। एवं खलु? अतः तत्र अनेकाल्त्वादेव सर्वादेशः उच्यते। यदा तु आदेशः जातः जसम् अपाकृत्य अथवा जसस्थाने एषः शी आरूढः आसीनः अथवा आगतः आदेशत्वेन, तदा अस्य अधुना प्रत्ययत्वं सम्पन्नं वर्तते। कुतः? स्थानिवदादेशो नल्विधौ, आदेशः स्थानिवद्भवति, शी इति स्थानिवद्भवति, स्थानिकः जस्, सः कः प्रत्ययः, तस्मिन् विद्यमानं प्रत्ययत्वं च शी इति आदेशे सङ्क्रान्तम्। अधुना शी इति प्रत्ययः अस्ति। अधुना अस्य लशक्वतद्धिते इत्यनेन सूत्रेण अस्मिन् विद्यमानस्य शकारस्य इत् संज्ञा भवितुम् अर्हति वा न वा? अतः अग्रिमं कार्यं निर्बाधम्। तर्हि एषः अस्ति अत्रत्यः मुख्यः विषयः। नाम प्रकृते यावत्पर्यन्तं सर्वादेशः न भवति तावत्पर्यन्तं शी इत्यस्य शकारस्य इतसंज्ञां कर्तुं लशक्वतद्धिते इत्यस्मै सूत्राय यन्निमित्तम् अपेक्षितं तन्निमित्तमेव न प्राप्यते। अतः तत्र तस्य स्थाने यदा जसः स्थाने यदा शी प्रत्ययः आगच्छति, शी इति आदेशो भवति, तदनन्तरं तस्य प्रत्ययत्वमपि वर्तते, ततः लशक्वतद्धिते इत्यस्य प्रवृत्तिः भवति, ततः एषः शी षित् सम्पद्यते। यावत्पर्यन्तम् आदेशः एव न जातः वर्तते तावत्पर्यन्तम् एषः शी षित् कथम्? षित् नास्ति यदि, तर्हि अनेकाल्त्वात् षित्वात् सर्वादेशः कर्तुं न शक्यते अनेकाल् षित् सर्वस्य इत्यनेन सूत्रेण। परन्तु अनेकाल्त्वं तु तस्य न क्वापि गतम् इति कृत्वा अनेकाल्त्वादेव तत्र सर्वादेशः आदौ उच्यते। अयमेव सिद्धान्तः अत्र आश्रयणीयः। आम्, शसः विषये एवं नासीत्। रामान् द्वितीया विभक्तेः बहुवचने तत्र तथा नासीत् वा न वा? तत्र तु शस् इति स्वयं प्रत्ययः वर्तते, सः कश्चन आदेशः नास्ति इति अवधानं कर्तव्यं। स तु स्वयमेव प्रत्ययः वर्तते, अतः साक्षात् लशक्वतद्धिते इति सूत्रं प्रवर्तते, शकारस्य इति संज्ञां करोति, अतः षित्वात् सत्यं तत्र तु आदेशप्रसङ्गः एव नास्ति। तत्र तु शसा कस्यापि स्थाने भाव्यमिति नास्ति। अतः अहं क्वचित् अन्यत्रेव, नाम एवमेव सोऽपि आदेशः अस्ति, किञ्चित् बुद्धिः आगता आसीत् मम, परन्तु कस्य स्थाने एषः आदेशः कर्तव्यः शस् इति यदा चिन्तितं, सत्यं सः तु आदेशः नास्ति। परन्तु तथापि तत्र साक्षात् इति संज्ञां कर्तुं क्लेशो नास्ति। कुतः? सः स्वयं प्रत्ययः वर्तते। शी इति तु प्रत्ययत्वेन न क्वापि पठितः, सः तु आदेशः अस्ति। प्रत्ययत्वं सम्प्राप्नोति सः, अयमादेशोऽपि, परन्तु सर्वादेशात् परमेव। जसः स्थाने आदेशत्वेन आगच्छति, ततः परं तस्मिन् प्रत्ययत्वं प्रविशति, ततः परं तत्र इतसंज्ञा भवति इत्यस्ति कश्चन विशेषः। सम्यक्। वस्तुतः अत्र यः मुख्यः विषयः अस्ति, आहत्य अस्माभिः चर्चनीयः अस्ति, सः सर्वोऽपि सम्पन्नः। तथापि किं ग्रन्थकारः कथयति, कथञ्च व्याख्याता तत्र उपस्थापयन् अस्ति, तत्सर्वमपि वयम् अग्रिमे पाठे पठिष्यामः।
अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं क्रियते मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च अस्माकं क्रमे अजन्तपुल्लिङ्गप्रकरणस्यास्य एषः 28 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।